कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। कृष्णाय वासुदेवाय देवकीनन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः। ओम नमो भगवते वासुदेवाय। श्रीमद्भागवते द्वादशस्कन्धे अथ षष्ठोऽध्यायः। सूत उवाच एतन्निशम्य मुनिनाभिहितं परीक्षित् व्यासात्मजेन निखिलात्मदृशा समेन तत्पादमूलमुपसत्य न तेन मूर्ध्ना बद्धाञ्जलिस्तमिदमाह स विष्णुरातः। राजोवाच सिद्धोऽस्म्यनुगृहीतोऽस्मि भवता करुणात्मना श्रावितो यच्च मे साक्षात् अनादिनिधनो हरि नात्यद्भुतमहं मन्ये महतामच्युतात्मनाम् अज्ञेषु तापतप्तेषु भूतेषु यदनुग्रह पुराणसंहितामेताम् अश्रौस्म भवतो वयं यस्यां खलुत्तमश्लोको भगवान् अनुवर्ण्यते भगवंस्तक्षकादिभ्यो मृत्युभ्यो न विवेभ्यहं प्रविष्टो ब्रह्मनिर्वाणम् अभयं दर्शितं त्वया अनुजानीहि मां ब्रह्मन् वाचं यच्छाम्यधोक्षजे मुक्तकामाशयं चेतः प्रविश्य विसृजाम्यशून् अज्ञानं च निरस्तं मे ज्ञानविज्ञाननिष्ठया भवता दर्शितं क्षेमं परं भगवतः पदं। सूत उवाच इत्युक्तस्तवनुज्ञाप्य भगवान् वादरायणिः जगाम भिक्षुभिः साकं नरदेवेन पूजितः परीक्षिदपि राजर्षिरात्मन्यात्मानमात्मना समाधाय परं दध्यौ अस्पन्दाशुर्यथा तरुः प्राकूले वर्हिषासीनो गङ्गाकूल उदङ्मुखः ब्रह्मभूतो महायोगी निसङ्गच्छिन्नसंशयः तक्षकप्रहितो विप्रा क्रुद्धेन द्विजसूनुना हन्तु कामो नृपं गच्छन् ददर्श पथि कश्यपं तं तर्पयित्वा द्रविणैर्निर्वृत्य विषहारिणं द्विजरूप प्रतिच्छन्न कामरूपो दशन्नृपं ब्रह्मभूतस्य राजर्षेर्देहो हि गरलाग्निना बभूव भस्मसात् सद्यः पश्यतां सर्वदेहिनां हाहाकारो महानासीत् भुवि खेदिषु सर्वतः विस्मिताय भवन् सर्वे देवासुरनरादयः देवदुन्दुभयो नेदुर्गन्धर्वाप्सरसो जगुः ब्रवशु पुष्पवर्षाणि विबुधा साधुवादिनः जन्मेजय स्वपितरं श्रुत्वा तक्षकभक्षितं यथा जुहाव संक्रुद्धो नागान् सत्रे सह द्विजैः सर्पशत्रे समिद्याग्नौ दह्यमानान् महोरगान् दृष्ट्वेदं भयसंविघ्नस्तक्षकशरणं ययौ अपश्यंस्तक्षकं तत्र राजा पारीक्षितो द्विजान् उवाच तक्षक कस्मान् न दह्येतोरगाधमः तं गोपायति राजेन्द्र शक्रशरणमागतं तेन संस्तवितः सर्पस्तस्मान्नाग्नौ पतत्यशौ पारीक्षित इति श्रुत्वा प्राहरित्वज उदारधीः सहेन्द्र तक्षको विप्रा नाग्नौ किमतिपात्यये पात्यते तच्छ्रुत्वा जुहुर्विप्रा सहेन्द्रं तक्षकं मखे तक्षकासु पतस्वेह सहेन्द्रेण मरुत्वता इति ब्रह्मोदिताक्षेपै स्थानादिन्द्रप्रचालितः बभूव सम्भ्रान्तमतिः सविमानस्तक्षकः तं पतन्तं विमानेन सह तक्षकमम्बरात् विलोक्याङ्गीरसप्राह राजानं तं बृहस्पतिः नैष त्वया मनुष्येन्द्र वरमर्हति सर्पराट् अनेन पीतम् अमृतम् अथवा अजरामरः जीवितं मरणं जन्तोर्गतिस्वैनैव कर्मणा राजंस्ततोऽन्यो नान्यस्य प्रादाता सुखदुःखयोः सर्पचौराग्निविद्युद्भ्य चतुर्व्याध्यादिभिर्नृप पञ्चत्वमृच्छते जन्तुर्भुक्त आरब्धकर्म तत् तस्मात् सत्रमिदं राजन् संस्थीयेताभिचारिकं सर्पा अनागशो दग्धा जनेदिष्टं हि भुज्यते। सूत उवाच
इत्युक्तो स तथेत्याह महर्षिर्मानयन् वचः सर्पशत्रादुपरतः पूजयामाश वाक्पतिं शैषा विष्णोर्महामाया वाद्यया लक्षणायया मोहन्त्यस्यैवात्मभूता भूतेषु गणवृत्तिभिः न यत्र दम्भीत्यभया विराजिता मायात्मवादेशकदात्मवादिभिः न यद्विवादो विविधस्तदाश्रयो मनश्च सङ्कल्पविकल्पवृत्तियत् न यत्र सज्जं सजतो भयो परं श्रेयश्च जीवस्त्रिविरन्वितस्त्वहं तदेतदुस्सादितवाद्यवादकं निषिद्य चोर्मिन् विरमे स्वयं मुनिः परं पदं वैष्णवमामनन्ति तत् यन्नेति नेतीत्येतदुस्तिरिक्षवः विषिज्य दौरात्म्यमनन्यसौहृदा हृदोपगुह्यावशतं समाहितैः तो एतदधिगच्छन्ति विष्णो यत्परमं पदम् अहं ममेति दौर्जन्यं न येषां देहगेहजम् अतिवादांस्तितिक्षेत नावमन्येत कश्चन न चेमं देहमाश्रित्य वैरं कुर्वीत केनचित् नमो भगवते तस्मै कृष्णाय कुण्ठमेधसे यत्पादाम्बुरहध्यानात् संहितामद्यगामिमां शौनक उवाच कैलादिर्व्यासशिष्यैर्वेदाश्चार्यैर्महात्मभिः वेदाश्च कथिता व्यस्ता एतत् सौम्याविदेहिनः सूत उवाच समाहितात्मनो ब्रह्मण परमेष्ठिनः हृदाकाशादभुन्नादो वृत्तिरोधाद्विभाव्यते यदुपासनया ब्रह्मन् योगिनो मलमात्मनः द्रव्यक्रियाकारकाख्यं धूत्वा यान्त्यपुनर्भवं तत्रो भूत्रिवदहङ्कारो यो व्यक्तप्रभवस्वराट् यत्तलिङ्गं भगवतो ब्रह्मण परमात्मनः शृणोति य इमं स्फोटं सुप्तश्रोते च शून्यदृक् येन वाग्व्यज्यते यस्य व्यक्तिराकाश आत्मनः स्वधाम्नो ब्रह्मणो साक्षात् वाचक परमात्मनः स सर्वमन्त्रोपनिषेद् वेदबीजं सनातनं तस्य हांसंश्रयो वर्णा अकाराद्या भृगुद्वः धार्यन्ते यस्त्रयो भावा गुणनामार्थवृत्तयः ततोऽक्षरसमानायम् औषजद्भगवानजः अन्धस्थो स्म स्वरस्पर्श ह्रस्वदीर्घाधिलक्षणं तेनाशौ चतुरो वेदांश्चतुर्भिर्वदनैर्विभुः सव्याहृतिकांशोकारांश् चातुहोत्र विवक्षया पुत्रानध्यापयांतांस्तु ब्रह्मर्षीन् ब्रह्मको विदान् ते तु धर्मोपदेष्टारः स्वपुत्रेभ्यः समादिशन् ते परम्परया प्राप्तस्तत्तशिष्यैर्धतव्रतैः चतुर्युगेष्वतव्यस्ता द्वापरादौ महर्षिभिः क्षीणायुष क्षीणसत्त्वान् दुर्मेधान् वीक्ष्य कालतः वेदान् ब्रह्मर्षयो व्यस्यन् हृदयस्याच्युतनोदिताः अस्मिन्नप्यन्तरे ब्रह्मन् भगवान् लोकभावनः ब्रह्मेशाद्यैर्लोकपालैर्याचितो धर्मगुप्तये पराशरा सत्यवत्याम् अंशांश कलया विभुः अवतीर्णो महाभाग वेदं चक्रे चतुर्विधं ऋग् अथर्वयजुःसाम्नां राशीनुद्धृत्य वर्गशः चतुस्संहिता चक्रे मन्त्रैर्मयगणा इव तासां स चतुरः शिष्यान् उपाहूय महामतिः एकैकां संहितां ब्रह्मन् एकैकस्मै ददौ विभुः कैलाय संहितामाद्यां ब्रव्यच्याख्यामुवाचः वैशम्पायनसंज्ञाय निगदाख्यं यजुर्गणं साम्नां जैमिनये प्राह तथा छन्दोगसंहिताम् अथर्वाङ्गीरसीं नाम स्वशिष्याय सुमन्तवे पैलस्वसंहितामूचे इन्द्रप्रमितये मुनिः वाष्कलाय च सोप्याः शिष्येभ्यः संहितां स्वकां चतुर्धा व्यस्यबोध्याय याज्ञवल्काय भार्गव पराशरायाग्निमित्रे इन्द्रप्रमितिरात्मवान् अध्यापयत्संहितां स्वां माण्डुकेयमृषिं कविम् तस्य शिष्यो देवमित्रः सौभर्यादिव्यऊचिवान् शाकलस्तत्सुतः स्वां तु पञ्चदाव्यस्य संहितां वात्समुद्गलशालीय गौखल्य शिशिरेष्वधात्
जातुकर्णस्य तशिष्यः स निरुक्तां स्वसंहितां बलाकपैजवैताल विरजेभ्यो ददौ मुनिः वाष्कली प्रतिशाखाभ्यो बालखल्याख्यसंहितां चक्रे बालाय निर्भज्यः कासारश्चैव तां ददुः ब्रव्रचा संहिता येता एभिर्ब्रह्मर्षिभिर्हृदता श्रुत्वैतच्छन्दसां व्यासं सर्वपापैः प्रमुच्यते वैशम्पायनशिष्या वै चरकाध्वर्यवो भवन् यच्चेरुर्ब्रह्महत्याः क्षपणं स्वगुरुर्वृतं याज्ञवल्क्यस्य तशिष्य आहाहो भगवन् कियत् चरितेनाल्पसाराणां चरिष्येऽहं सुदुश्चरम् इत्युक्तो गुरुरप्याह कुपितो यायलं त्वया विप्रावमन्त्रा शिष्येण मदधीतं त्यजाश्विति देवरातश्रुतशोऽपिच्छ्रदित्वा यजुषां गणं ततो गतोऽथ मुनयो ददृशुस्तान् यजुर्गणान् यजूंसि तितरा भूत्वा तल्लोलुपतया ददुः तैत्तिरीया इति यजुः शाखा आशंसुपेशलाः याज्ञवल्क्यस्ततो ब्रह्मन् छन्दांशधिगवेशयन् गुरोर्विद्यमानानि सुपस्तेर्कमीश्वरम् याज्ञवल्क उवाच ओं नमो भगवते आदित्याय अखिलजगत्ताम् आत्मस्वरूपेण कालस्वरूपेण चतुर्विध भूतनिकायानां ब्रह्मादिस्तम्भपर्यन्तानाम् अंतर्हृदयेषु बहिरपि चाकाश एवोपाधिना व्यवधीयमानो भवान् एक एव क्षण लव निमेषावयवोपचित संवत्सर गणेनापामादान विसर्गाभ्याम् इमां लोकयात्राम् अनुवहति यदुहवाव विवदर्शव सवनम् अहरहाम्नाय विधिनोपतिष्ठमानानाम् अखिलदुरितव्रजिन बीजावभर्जन भगवतः समभिधीमहि तपनमण्डलम् यह इहवाव स्थिरचर निकराणां निजनिकेतनानां मन इन्द्रिया सुगणानाम् आत्मनः स्वयं आत्मान्तरयामी प्रणोदयति य एवेवं लोकमतिकराल वदनान्धकार संज्ञा जगरग्रहगलितं मृतकमिव विचेतनम् अवलोक्याननुकम्पया परमकारुणिक ईक्षयैवोत्थाप्या अहरह अनुशवनं श्रेयसि स्वधर्माख्यात्मावस्थाने प्रवर्तयत्यवनि प्रतिर्वासाधूनां भयमुदीरयन्नटति परित आशापालैस्तत्र तत्र कमलकोशाञ्जलिभिरुपाहृतार्हणः अतः भगवंस्तव चरणनलिनयुगलं त्रिभुवनगुरुभिर्वन्दितम् अहं यातयाम् अयजुः काम उपसरामीति। सूत उवाच एवं सुत स भगवान् वाजिरूपधरो हरिः यजूंशयातयामानि मुनयेदात्प्रसादितः यजुर्भिरकरो शाखा दशपञ्चशतेर्विभुः जगृहुर्वाजसन्न्यस्ता काण्डमाद्यन्दिनादयः जैमिने सामगस्यासीत् सुमन्तुस्तनयो मुनिः शृण्वास्तु तत्सुताताभ्याम् एकैकां प्राह संहितां सुकर्मा चापि तत्शिष्यः सामवेदतरोर्महान् सहस्रसंहिताभेदं चक्रे शाम्नां ततो द्विजः हिरण्यनावकौशल्य पौष्यञ्जिश्च सुकर्मणः शिष्यो जगृहृतुश्चान्य आवन्त्यो ब्रह्मवित्तमः उदीच्या सामगा शिष्या आसन् पञ्चशतानि वै पौष्यञ्जावन्त्ययोश्चापि तांश्च प्राच्यान् प्रचक्षते लौगाक्षिर्माङ्गलीकुल्यः कुक्षिरेव च पौष्यजिशिष्या जगृहुर्संहितास्ते शतं शतं गतो हिरण्यनाभस्य चतुर्विंशतिसंहिताः शिष्य ऊचे स्वशिष्येभ्यः शेषा आवन्त्य आत्मवान्। जय जय स्वस्ति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां द्वादशस्कन्धे वेदशाखाप्रणयनं नाम षष्ठोऽध्यायः। श्रीबालकृष्णचरणार्पणमस्तु। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। कृष्णाय वासुदेवाय देवकीनन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः। श्रीगोविन्दाय नमो नमः।